सदानन्दतीर्थत्रैलोक्याचार्यपादोज्ज्वलजलजलसत्त्वां सबोऽस्मान् पुनन्तु वाचां यत्र प्रणेत्री त्रिभुवनमहिता शारदा शारदेन्दुं ज्योत्स्नावद्भस्मितश्री भवनितकुकुभा प्रेमभारं भवार उत्कण्ठा कुण्ठकोलाहलजविदिता जत्र सेवानुवृद्धप्राज्ञात्मज्ञानदूतां गतवसुमनो मौलिरत्नावलीनां भक्त्युद्रेकावगाढप्रकटनकटात्कारसङ्घृष्यमाण प्रान्तप्राग्राम्यपीठो स्थितकनकरदपिञ्जरारञ्जिताशाः जन्माधिव्याज्यपाधिप्रतिहतिविरह प्रापकाणां गुणानां मग्राणां मत्पकाणां चिरमुदितचिदानन्द तन्दोहदानाम् एतेषामीशदोषप्रमुषितमनसां देशिणां दूषकाणां दैत्यानामार्तिमन्दे तमसि विदधतां संस्तवेनास्मि शक्तः अस्याविष्टत्तुकामं कलिमलकलुषेऽस्मिन् जने ज्ञानमार्गं वन्द्यं चन्द्रेन्द्ररुद्रद्युमणिपणिवयो नायकाद्यैर्यहाद्याः मद्भाक्यं मन्त्रसिद्धं किमुदत्कृतवतो मारुतस्यावतारं पातारं पारमीट्यं पदमविपदः प्राप्तुरापन्नवंसाम् उद्यद्विद्युत्प्रचण्डां विजरतिनकरव्याप्तलोकावकाशो विद्वद्भीमो भुजेयो युदितदिनकरा भाङ्गदाढ्यप्रकाण्डे